चपलो दैत्यान् बाल्येऽपि नाशयत्यहो। अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा। दैत्या नानाविधा दुष्ट साधु देवद्रुहखलाः। अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं वक्तुमर्हसि। मुनिरुवाच ध्यायेत् सिंहगतं विनायकममं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममं षड्बाहुकं सिद्धिदं। द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः। नयने भालचन्द्रस्तु गजास्यस्त्वोष्ठपल्लवौ। व्यूहां पातु गणः क्रीडश्चिबुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः। श्रवणो पाशपाणिस्तु नासिकां चिन्तितार्थदः। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः। स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बो जठरं महान्। धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। गणक्रीडो जानुजङ्घे ऊरू मङ्गलमूर्तिमान्। एकदन्तो महाबुद्धिः पादौ कुल्फौ सदावतु। क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः। अङ्गुलीश्च नखान् पातु पद्महस्तो रिनाशनः। सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु। अनुक्तमपि यत्स्थानं धूम्रकेतुः सदावतु। आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु। प्राच्यां रक्षतु बुद्धीश आग्नेयां सिद्धिदायकः। दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः। प्रतीच्यां विघ्नहर्ताव्यात् वायव्यां गजकर्णकः। कौबेर्यां निधिपः पायात् ईशान्यामीशनन्दनः। दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नरत्। राक्षसासुरवेताल ग्रहभूतपिशाचतः। पाशाङ्कुशधरः पातु रजः सत्त्वतमस्मृतिः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं। वपुर्धनं च धान्यं च गृहान् दारासुतान् सखीम्। सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा। कपिलो जाविकं पातु गजाश्वान् विकटोऽवतु। भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् श्रुतिः। न भयं जायते तस्य। यक्ष रक्षः पिशाचतः। त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत्। यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत्। युद्धकाले पठेद्यस्तु विजयं प्राप्नुयादृतम्। मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि। सप्तवारं जपेदेतत् दिनानामेकविंशतिं तत्फलम् अवाप्नोति साधको नात्र संशयः। एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वध्यं च मोचयेत्। राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिश्च सभां जयेत्। इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये। मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम्। यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित्। राक्षसासुरवेताल दैत्यदानवसम्भवा। इति श्रीगणेशपुराणे गणेशकवचं सम्पूर्णम्। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभम्। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम्। देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः। नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघृणि पातु वदनं वेदभानः। जिह्वा मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरः पातु। सुखं पुष्टिं च विन्दति। ॐ अस्य श्रीगायत्रीकवचस्य ब्रह्मा ऋषि गायत्री छन्दो गायत्री देवता। ॐ भूः ह्रीं बीजं भुवः णिं शक्तिः स्वः यं कीलकम्। गायत्री प्रसादसिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। पञ्चवक्त्रां दशभुजां सूर्यकोटि समप्रभां सावित्रीं ब्रह्मवरदां चन्द्रकोटि सुशीतलां त्रिनेत्रां सितवक्त्रां च मुक्ताहार विराजितां वराभयाङ्कुशकुशा हेमपात्राक्षमालिकाः शङ्खचक्राब्ज युगलं कराभ्यां दधतीं परां सितपङ्कजसंस्थां च हंसारूढां सुखस्मितां ध्यात्वैवं मानसां भोजे गायत्री कवचं जपेत्। ब्रह्मोवाच। विश्वामित्र महाप्राज्ञ गायत्री कवचं शृणु। यस्य विज्ञानमात्रेण त्रैलोक्यं वशयेत् क्षणात्। सावित्री मे शिरः पातु शिखायाममृतेश्वरी ललाटं ब्रह्मदैवत्या भ्रुवौ मे पातु वैष्णवी कर्णौ मे पातु रुद्राणी सूर्या सावित्रिकाम्बके गायत्री वदनं पातु शारदा दशनच्छदौ। द्विजान्यज्ञप्रिया पातु रसनायां सरस्वती साङ्ख्यायनी नासिकां मे कपोलो चन्द्रहासिनी चिबुकं वेदगर्भा च। कण्ठं पात्वघनाशिनी। स्तनौ मे पातु इन्द्राणी। हृदयं ब्रह्मवादिनी। उदरं विश्वभोक्त्री च नाभौ पातु सुरप्रिया। जघनं नारसिंही च पृष्ठं ब्रह्माण्डधारिणी। पार्श्वो मे पातु पद्माक्षी। गुह्यं गोगोप्त्रिकावतु। ऊर्वोरोङ्काररूपा च जान्वोः सन्ध्यात्मिकावतु। जङ्घयोः पातु अक्षोभ्या। गुल्फयोर्ब्रह्मशीर्षका। सूर्यापदद्वयं पातु चन्द्रापादाङ्गुलीषु च। सर्वाङ्गं वेदजननी पातु मे सर्वदा नघा। इत्येतत् कवचं ब्रह्मन् गायत्र्याः सर्वपावनम्। पुण्यं पवित्रं पापघ्नं सर्वरोगनिवारणम्। त्रिसन्ध्यं यः पठेत् विद्वान् सर्वान् कामानवाप्नुयात्। सर्वशास्त्रार्थ तत्त्वज्ञः स भवेत् वेदवित्तमः। सर्वयज्ञफलं प्राप्य ब्रह्मान्ते समवाप्नुयात्। प्राप्नोति जपमात्रेण पुरुषार्थाश्चतुर्विधान्। इति विश्वामित्र संहितोक्तं गायत्रीकवचं सम्पूर्णम्। यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह। अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकम् पश्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गाः प्रकीर्तिता उक्तान्यतानि नामानि ब्रह्माणैव महात्मना। अग्निना दह्यमानस्तु शत्रुमध्ये गतो रणे विषमे दुर्गमे चैव भयार्ताः शरणं गतः। न तेषा जायते किञ्चिदशुभं रणसङ्कटे। नापदं तस्य पश्यामि शोकदुःखभयं नहि। यैस्तु भक्त्या स्मृतानूनं तेषां वृद्धि प्रजायते। ये त्वां स्मरन्ति देवेशि रक्षसे तान् न संशयः। प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना। माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया। श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता। इत्येत्या मातरा सर्वा सर्वयोगसमन्विता नानाभरणशोभाढ्या नानारत्नोपशोभिता। दृश्यन्ते रथमारूढा देव्यक्रोधसमाकुला शङ्खं चक्रं गदां शक्तिं हलं न मुसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च शाङ्गमायुधमुत्तमम्। दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानि त्वं देवानां च हिताय वै। नमस्तेऽस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनि। त्राहि मां देवि दुष्प्रेक्षे शत्रूणां भयवर्धिनी। प्राचां रक्षतु मामैन्द्री आग्नेयामग्निदेवता। दक्षिणेव तु वाराही नैऋत्यां खड्गधारिणी। प्रतीच्यां वारुणी रक्षेद् वायव्यां मृगवाहिनी। उदीच्यां पातु कौमारी ऐशान्यां शूलधारिणी। ऊर्ध्वं ब्रह्माणि मे रक्षेद्दधस्ताद्वैष्णवी तथा। एवं दश दिशो रक्षेत् चामुण्डा शववाहना। जया मे चाग्रतः पातु विजया पातु पृष्ठतः। अजिता वामपार्श्वे तु दक्षिणे चापराजिता। शिखामुद्योतिनी रक्षेत् उमामूर्ध्नि व्यवस्थिता। मालाधरी ललाटे च भ्रुवौ रक्षेद् यशस्विनी। त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके। शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी। कपोलो कालिका रक्षेत् कर्णमूले तु शाङ्करी। नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका। अधरे चामृतकला जिह्वायां च सरस्वती। दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका। घण्टिका चित्रघण्टा च महामाया च तालुके। कामाक्षी चिबुकं रक्षेत् वाचं मे सर्वमङ्गला। दिवायां भद्रकाली च पृष्ठवंशे धनुर्धरी। नीलग्रीवा बहिः कण्ठे नलिकां नलकूबरी। स्कन्धयो खड्गिनी रक्षेत् बाहु मे वज्रधारिणी। हस्तयोर्दण्डिनी रक्षेत् अम्बिका चाङ्गुलीषु च। नख सिंही च पादपृष्ठे तु तैजसी पादाङ्गुलीषु श्रीरक्षेत् पादाधस्तनवासिनी नखान् द्रष्टा कराली च केशान् श्वेष्वोर्ध्वकेशिनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसामांसान्यस्थिमेन्दासि पार्वती अन्त्राणि कालरात्रिश्च वित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखज्वालाम् अभिद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षे छाया छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षेन्मे धर्मधारिणी प्राणापानौ तथा व्यानमुदानं च समानकं वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजस्तमश्चैव रक्षेन्नारायणी सदा आयो रक्षतु वाराही धर्मं रक्षतु वैष्णवी यशः कीर्तिलक्ष्मीं च धनं विद्या च चक्रिणी गोत्रम् इन्द्राणि मे रक्षेत् पशुं मे रक्ष चण्डिके पुत्रान् रक्षेन्महालक्ष्मी भार्यान् रक्षतु भैरवी पन्थानं सुपथा रक्षेन्मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मी विजया सर्वतः स्थिता। रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी। पद्मेकं न गच्छेतु यदि शुभमात्मना कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजया सार्वकालिकः। यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमैश्वर्यम् अतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजिता त्रैलोक्ये तु भवेत् पूजा कवचेनावृता पुमान्। इदं तु देव्या कवचं देवानामपि दुर्लभं यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येष्वपराजिता जीवेत् वर्षशतं साग्रम् अपमृत्यो विवर्जितः। नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादया स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम्। अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचरा खेचराश्चैव जलजाश्चोपदेशिका। सहजा कुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षाचरा घोर डाकिनश्च महाबला ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताल कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात्तस्य कवचे हृदि संस्थिते मानोन्नतिर्भवेद्राज्ञस्तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डी। कृत्वा तुं कवचं पुरा। यावद्भूमण्डलं धत्ते सशैलवनकाननं तावत्तिष्ठति मेदिन्यां सन्तति पुत्रपौत्रिकी। देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः। लभते परमं रूपं शिवेन सह मोदते। इति देव्याः कवचं सम्पूर्णम्। हरिर्विदध्यान् मम सर्वरक्षां नस्त्याङ्घ्रिपद्म पतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चाप पाशान् दधानोऽष्टगुणोऽष्टबाहु। जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात्। स्थलेषु मायावटु वामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः। दुर्गेष्वटौ व्याजिमुखादिषु प्रभु पायान् नृसिंहो सुरयूथपारि। विमुच्यतो यस्य महाट्टहासं दिशो विने दुर्ण्यपतंश्च गर्भः। रक्षत्वसौ माध्वनि यज्ञकल्पः स्वतंष्ट्रयोन्नीतधरो वराः। रामो त्रिकूटेष्वथ विप्रवासे स लक्ष्मणो व्याद्भरताग्रजोऽस्मान्। मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात्। दत्तस्त्वयोगादथ योगनाथ पायाद्गुणेश कपिलः कर्मबन्धात्। सनत्कुमारोऽवतु कामदेवाद्धयशीर्षा मां पथि देवहेलनात्। देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात्। धन्वन्तरिः भगवान् पात्वपथ्याद् द्वन्द्वाद्भया दृषभो निर्जितात्मा। यज्ञश्च लोकादवतार्चनान्ताद् बलो गणात् क्रोधवशादहीन्द्र। द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात्। कल्किः कलेः कालमलात् प्रपातु धर्मावनायोरुकृतावतार। मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गवमात्तवेणु। नारायण प्राण उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणि। देवोपराण्ये मधुहोग्रधन्वा सायं त्रिधा। निशीथ एकोऽवतु पद्मनाभ श्रीवत्सधामा पररात्र ईश प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्ति चक्रं युगान्तानलतिग्मनेमि भ्रमत् समन्ताद् भगवत् प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसेन्यमाशु कक्षं यथा वातसखो हुताश गदेशनिस्पर्शनविस्फुलिङ्गे निष्पिण्ढि निष्पिण्ढ्य जितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहांश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमथप्रेतमातृ पिशाच विप्र ग्रहघोरदृष्टिन् दरेन्द्रवित्रावय कृष्णपूरितो भीमस्वनोरे हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्यम् ईश प्रयुक्तो मम छिन्धि छिन्धि चक्षुंषि चर्मञ्छतचन्द्रछादय द्विषामघोनां हर पापचक्षुषाम् यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्योऽंहोभ्य एव वा सर्वाण्येतानि भगवन् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयन् सत्यो येन श्रेयः प्रतीपकः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेन स्वनामभिः सर्वापद्भ्यो हरेर्नामरूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितस्वयं भूषणायुद्धलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः। विदिक्षु दिक्षूर्ध्वमध समन्ताद् अन्तर्बहिर्भगवान् नारसिंह प्रहापयन् लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजः। कवचं सर्वकामदं यस्य विज्ञानमात्रेण भवेत् साक्षात् सदाशिवः। अथ वक्षे माहेशं कवचं सर्वकामदं यस्य विज्ञानमात्रेण भवेत् साक्षात् सदाशिवः। नार्चनं तस्य देवो हि मन्त्रमात्रं जपेन्नरः स भवेत् पार्वतीपुत्रः सर्वशास्त्रपुरस्कृतः। नार्चनं तस्य देवो हि मन्त्रमात्रं जपेन्नरः स भवेत् पार्वतीपुत्रः सर्वशास्त्रपुरस्कृतः। विद्यार्थिभिः सदा सेव्या धनदात्री विशेषतः धनार्थिभिः सदा सेव्या कमला विष्णुवल्लभा। विद्यार्थिभिः सदा सेव्या धनदात्री विशेषतः धनार्थिभिः सदा सेव्या कमला विष्णुवल्लभा। कमला विष्णुवल्लभा। कमला विष्णुवल्लभा। नारद उवाच एकदा सुखमासीनं शङ्करं लोकशङ्करं पप्रच्छ गिरिजाकान्तं कर्पूरधवलं शिवम्। पार्वती उवाच भगवन् देवदेवेश लोकनाथ जगद्गुरो शोकाकुलानां लोकानां केन रक्षा भवेत् ध्रुवम्। सङ्ग्रामे सङ्कटे घोरे भूतप्रेतादिके भये दुःखदावाग्निसन्तप्तं चेतसां दुःखभागिनाम्। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि लोकानां हितकाम्यया विभीषणाय रामेण प्रेम्णा दत्ते च यत्पुरा कवचं कपिनाथस्य वायुपुत्रस्य धीमतः गुह्यं ते सम्प्रवक्ष्यामि विशेषात् शृणु सुन्दरि। अथ विनियोगः। ॐ अस्य श्रीहनुमत्कवचस्तोत्रमन्त्रस्य श्रीरामचन्द्रऋषिः अनुष्टुप्छन्दः श्रीमहावीरो हनुमान् देवता मरुतात्मज इति बीजम्। ॐ अञ्जनी सूनुरिति शक्तिः। ॐ ह्रैं ह्रीं ह्रौं इति कवचम्। ॐ स्वाहा इति कीलकम्। लक्ष्मणप्राणदाता इति बीजम्। मम सकलकार्यसिद्ध्यर्थे जपे विनियोगः। ॐ अथ न्यासः। ॐ ह्रां अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनीभ्यां नमः। ॐ ह्रूं मध्यमाभ्यां नमः। ॐ ह्रैं अनामिकाभ्यां नमः। ॐ ह्रूं कनिष्ठिकाभ्यां नमः। ॐ ह्रः करतलकरपृष्ठाभ्यां नमः। ॐ अथ हृदयादिन्यासः। ॐ अञ्जनीसूनवे हृदयाय नमः। ॐ रुद्रमूर्तये शिरसे स्वाहा। ॐ वायुसुतात्मने शिखायै वषट्। ॐ वज्रदेहाय कवचाय हुं। ॐ रामदूताय नेत्रत्रयाय वौषट्। ॐ ब्रह्मास्त्रनिवारणाय अस्त्राय फट्। ॐ रामदूताय विद्महे कपिराजाय धीमहि तन्नो हनुमान् प्रचोदयात्। ॐ हूं फट् इति दिग्बन्धः। ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखप्रशस्तयशसं देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतम् उद्यन्मार्तण्डकोटिप्रकटरुचियुतं चारुवीरासनस्थम् मौञ्जी यज्ञोपवीताभरणरुचिशिखाशोभितं कुण्डलाढ्यं भक्तानामीष्टदन्तं प्रणतमुनिजनं वेदनादप्रमोदम् ध्यायेद्देवं विधेयं प्लवगकुलपतिं गोष्पदीं भूतवार्धिम्। वज्राङ्गं पिङ्गकेशाढ्यं स्वर्णकुण्डलमण्डितं नियुद्धकर्मकुशलं च पारावारपराक्रमम् वामहस्ते महावृक्षं दशास्य करखण्डनम् उद्यद्दक्षिणदोर्दण्डं हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजेत्। उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मरुतात्मजम् अपराजितनमस्तेस्तु नमस्ते रामपूजित। प्रस्थानं च करिष्यामि सिद्धिर्भवतु मे सदा। यो वारान्निर्विरोधेन। परिधिमल्पपल्वलमिवोल्लङ्घ्य प्रतापान्वितो वैदेहीघनशोकतापहरणो वैकुण्ठतत्त्वप्रियः। अक्षाद्युर्जितराक्षसेश्वरमहादर्पापहारी रणे सोऽयं वानरपुङ्गवो वतु सदा युष्मान् समीरात्मजः। वज्राङ्गं पिङ्गकेशं कनकमयलसत्कुण्डलाक्रान्तगण्डम् नानाविद्याधिनाथं करतलविधृतं पूर्णकुम्भं दृढं च भक्ताभीष्टाधिकारं विदधति च सदा सर्वदा सुप्रसन्नम्। त्रैलोक्यत्राणकारं सकलभुवनगं रामदूतं नमामि। उद्यल्लाङ्गूलकेशं प्रचयजलधरं भीममूर्तिं कपीन्द्रं वन्दे रामाङ्घ्रिपद्म भ्रमरपरिवृतं तत्त्वसारं प्रसन्नम्। वज्राङ्गं वज्ररूपं कनकमयलसत्कुण्डलाक्रान्तगण्डम् दम्भोलिस्तम्भसारप्रहरणविकटं भूतरक्षोधिनाथम्। वामे करे वैरिभयं वहन्तं शैलं च दक्षे निजकण्ठलग्नं दधानमासाद्य सुवर्णवर्णं भजे ज्वलत्कुण्डलरामदूतम्। पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमण्डलम् दिव्यदेवकदलीवनान्तरे भावयामि पवमाननन्दनम्। ईश्वर उवाच। इति वदति विशेषाद्राघवो राक्षसेन्द्रम् प्रमुदितवरचित्तो रावणस्यानुजो हि रघुवरवरदूतं पूजयामास भूयः स्तुतिभिरतिकृतार्थं स्वं परं मन्यमानः। वन्दे विद्युद्वलयसुभगं स्वर्णयज्ञोपवीतं करणद्वन्द्वे कनकरुचिरे कुण्डलं धारयन्तम् उच्चैरुष्यद्युमणिकिरणैः श्रोणिसम्भाविताङ्गं सत्कौपीनं कपिवरवृतं कामरूपं कपीन्द्रम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं सततं स्मरामि। ॐ नमो भगवते हृदयाय नमः। ॐ आञ्जनेयाय शिरसे स्वाहा। ॐ रुद्रमूर्तये शिखायै वषट्। ॐ रामदूताय कवचाय हुम्। ॐ हनुमते नेत्रत्रयाय वौषट्। अग्निगर्भाय अस्त्राय फट्। ॐ नमो भगवते अङ्गुष्ठाभ्यां नमः। ॐ वायुसूनवे तर्जनीभ्यां नमः। ॐ रुद्रमूर्तये मध्यमाभ्यां नमः। ॐ वायुसूनवे अनामिकाभ्यां नमः। ॐ अग्निगर्भाय करतलकरपृष्ठाभ्यां नमः। अथ मन्त्र उच्यते। ॐ ऐं ह्रीं श्रीं ह्रां ह्रूं ह्रैं ह्रूं ह्रः। ॐ ह्रीं ह्रूं ॐ नमो भगवते महाबलपराक्रमाय भूतप्रेतपिशाच शाकिनी डाकिनी यक्षिणी पूतनामारि महामारि यक्षराक्षसभैरव वेतालग्रहराक्षसादिकं हन हन भञ्जय भञ्जय मारय मारय शिक्षय शिक्षय महामाहेश्वर रुद्रावतार हुं फट् स्वाहा। ॐ नमो भगवते हनुमदाख्याय रुद्राय सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु रां ह्रीं ह्रूं ठं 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 फट् स्वाहा। ॐ नमो भगवते अञ्जनीगर्भसम्भूताय रामलक्ष्मणानन्दकाय कपिसैन्यप्रकाशनाय पर्वतोत्पाटनाय सुग्रीवसाधकाय रणोच्चाटनाय कुमारब्रह्मचारिणे गम्भीरशब्दोदयाय ॐ ह्रीं ह्रीं ह्रूं सर्वदुष्टनिवारणाय स्वाहा। ॐ नमो हनुमते सर्वग्रहान् भूतभविष्यद्वर्तमानान् दूरस्थान् समीपस्थान् सर्वकालदुष्टदुर्बुद्धिन् उच्चाटय उच्चाटय परबलानि क्षोभय क्षोभय मम सर्वकार्यं साधय साधय हनुमते। ॐ ह्रां ह्रीं ह्रूं फट् देहि। ॐ शिवं सिद्धिं ह्रां ह्रीं ह्रूं ह्रूं ॐ स्वाहा। ॐ नमो हनुमते परकृतयन्त्रमन्त्रपराहङ्कार भूतप्रेतपिशाच परदृष्टिसर्वविघ्नदुर्जनचेटकविद्या सर्वग्रहान् निवारय निवारय वद वद पच पच दल दल किल किल सर्वाणि कुयन्त्राणि दुष्टवाचं फट् स्वाहा। ॐ नमो हनुमते पाहि पाहि एहि एहि सर्वग्रहभूतानां शाकिनी डाकिनीनां विषमदुष्टानां सर्वविषयानाकर्षय मर्दय मर्दय भेदय भेदय मृत्युम् उत्पाटयोत्पाटय शोषय शोषय ज्वल ज्वल प्रज्वल प्रज्वल। भूत। भूतमण्डल प्रेतमण्डल पिशाचमण्डल निरासय निरासय भूतज्वर प्रेतज्वर चातुर्थिकज्वर विषमज्वर माहेश्वर ज्वरान् छिन्धि छिन्धि भिन्धि भिन्धि अक्षिशूल पक्षशूल शिरोभ्यन्तरशूल गुल्मशूल पित्तशूल ब्रह्मराक्षसकुल परकुल नागकुलविषं नाशय नाशय निर्विषं कुरु कुरु फट् स्वाहा। ॐ ह्रीं सर्वदुष्टग्रहान् निवारय स्वाहा। ॐ नमो हनुमते पवनपुत्राय वैश्वानरमुखाय हन हन पापदृष्टिं षण्डदृष्टिं हन हन हनुमदाज्ञया स्फुर स्फुर स्वाहा। श्रीरामचन्द्र उवाच हनुमान् पूर्वतः पातु दक्षिणे पवनात्मजः प्रतीचां पातु रक्षोघ्न उत्तरश्यामपारगः उदीचादूर्ध्वगः पातु केसरी प्रियनन्दनः अधश्च विष्णुभक्तस्तु पातु मध्यं च पावनः अवान्तरदिश पातु सीताशोकविनाशनः लङ्काविदाहकः पातु सर्वापद्भ्यो निरन्तरं सुग्रीवसचिवः पातु मस्तकं वायुनन्दनः भालं पातु महावीरो भ्रुवोर्मध्ये निरन्तरं नेत्रे छायापहारी च पातु नः प्लवगेश्वरः कपोलो कर्णमूले तु पातु श्रीरामकिङ्करः नासाग्रमञ्जनीसूनुः वक्त्रं पातु हरीश्वरः वाचं रुद्रप्रियः पातु जिह्वां पिङ्गललोचनः पातु दन्तान् फाल्गुनेष्टः चिबुकं दैत्यप्राणहृत् पातु कण्ठं च दैत्यारिः स्कन्धौ पातु सुरार्चितः भुजौ पातु महातेजाः करोतु चरणायुधः नखान्नखायुधः पातु कुक्षिं पातु कपीश्वरः वक्षो मुद्रापहारी च पातु पार्श्वं भुजायुधः लङ्काविभञ्जनः पातु पृष्ठदेशे निरन्तरं नाभिं च रामदूतस्तु कटिं पात्वनिलात्मजः गुह्यं पातु महाप्राज्ञः लिङ्गं पातु शिवप्रियः ऊरु च जानुनी पातु लङ्काप्रासादभञ्जनः जङ्घे पातु महाबाहुः गुल्फौ पातु महाबलः अचलोद्धारकः पातु पादौ भास्करसन्निभः पादान्ते सर्वसत्त्वाढ्यः पातु पादाङ्गुलीस्तथा सर्वाङ्गानि महाशूरः पातु रोमाणि चात्मवान् हनुमत्कवचं यस्तु। पठेद्विद्वान् विचक्षणः। स एव पुरुषः श्रेष्ठो भुक्तिं मुक्तिं च विन्दति। त्रिकालमेककालं वा पठेन्मासत्रयं सदा। सर्वान् रिपुन् क्षणे जित्वा स पुमान् शिवमाप्नुयात्। मध्यरात्रौ जले स्थित्वा सप्तवारं पठेद्यदि। क्षयापस्मारकुष्ठादि तापत्रयनिवारणम्। अर्कवारेष्वत्थमूले स्थित्वा पठति यः पुमान्। अचलां श्रियमाप्नोति सङ्ग्रामे विजयी भवेत्। यः करे धारयेन्नित्यं स पुमान् श्रियमाप्नुयात्। विवाहे दिव्यकाले च द्यूते राजकुले रणे। भूतप्रेतमहादुर्गे रणे सागरसम्प्लवे। दशवारं पठेद्रात्रौ मिताहारे जितेन्द्रियः। विजयं लभते लोके मानवेषु नराधिपः। सिंहव्याघ्रभये चोग्रे शरशस्त्रास्त्रपातने। शृङ्खलाबन्धने चैव काराग्रहणकारणे। कायस्थं वह्निदाहे क्षेत्रे घोरे सुदारुणे। शोके महारणे चैव ब्रह्मग्रहविनाशने। सर्वदा तु पठेन्नित्यं जयमाप्नोत्य संशयम्। भूर्जे वा वसने रक्ते क्षौमे वा तालपत्रके। त्रिगन्धेनाथवा मष्या लिखित्वा धारयेन्नरः। पञ्चसप्तत्रिलोहैर्वा ओपितं कवचं शुभम्। गले कट्यां बाहुमूले कण्ठे शिरसि धारितम्। सर्वान् कामानवाप्नोति सत्यं श्रीरामभाषितम्। इति एकमुखी हनुमत्कवचं समाप्तम्। ॐ हनुमते नमः। प्रथमं। वर्षशतं साग्रम् अपमृत्यु विवर्जिता। देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादता। लभते परमं रूपं शिवेन सह मोदते। इति देव्याः कवचं सम्पूर्णम्। अथ सरस्वती विश्वजयकवचम्। श्रीगणेशाय नमः। शृणुवत्स प्रवक्ष्यामि कवचं सर्वकामदम्। श्रुतिसारं श्रुतिसुखं श्रुत्युक्तं श्रुतिपूजितम्। उक्तं कृष्णेन गोलोके मह्यं वृन्दावने वने। रासेश्वरेण विभुना रासे वैरासमण्डले। अतीव गोपनीयं च कल्पवृक्षसमं परम्। अश्रुताद्भुतमन्त्राणां समूहश्च समन्वितम्। यद्धृत्वा भगवान् शुक्रः सर्वदैत्येषु पूजितः। यद्धृत्वा पठनाद् ब्रह्मा बुद्धिमान् च बृहस्पतिः। पठनात् धारणाद् वाग्मी कवीन्द्रो वाल्मीको मुनिः। स्वयंभुवो मनुश्चैव यद्धृत्वा सर्वपूजितः। प्रणादो गौतमः कण्वः पाणिनिः शाकटायनः। ग्रन्थं चकार यद्धृत्वा दक्षः कात्यायनः स्वयम्। धृत्वा वेदविभागं च पुराणान्यखिलानि च चकार लीलामात्रेण कृष्णद्वैपायन स्वयम्। शातातपश्च संवर्तो वसिष्ठश्च पराशरः। यद्धृत्वा पठनाद् ग्रन्थं याज्ञवल्क्यश्चकारसः। ऋष्यशृङ्गो भरद्वाजश्चास्तिको देवलस्तथा। जैगीलव्योऽथ जाबालिर्यद्धृत्वा सर्वपूजितः। कवचस्यास्य विप्रेन्द्र ऋषिरेव प्रजापतिः। स्वयं छन्दश्च बृहती देवता शारदा च सा। सर्वतत्त्वपरिज्ञानी सर्वार्थसाधनेषु च कवितासु च सर्वासु विनियोगः प्रकीर्तितः। श्रीं ह्रीं सरस्वत्यै स्वाहा। शिरो मे पातु सर्वतः। श्रीं वाग्देवतायै स्वाहा। भालं मे सर्वदावतु। ॐ सरस्वत्यै स्वाहेति श्रोत्रे पातु निरन्तरम्। ॐ श्रीं ह्रीं भारत्यै स्वाहा। नेत्रयुग्मं सदावतु। ऐं ह्रीं वाग्वादिन्यै स्वाहा। नासां मे सर्वतोऽवतु। ॐ ह्रीं विद्याधिष्ठातृदेव्यै स्वाहा। ओष्ठं सदावतु। ॐ श्रीं ह्रीं ब्राह्म्यै स्वाहेति दन्तपङ्क्तिं सदावतु। ओमित्येकाक्षरो मन्त्रो मम कण्ठं सदावतु। ॐ श्रीं ह्रीं पातु मे ग्रीवां स्कन्धौ मे श्रीः सदावतु। ॐ श्रीं विद्याधिष्ठातृदेव्यै स्वाहा। वक्षः सदावतु। ॐ ह्रीं विद्यास्वरूपायै स्वाहा। मे पातु नाभिकाम्। ॐ क्लीं ह्रीं वाण्यै स्वाहेति मम हस्तौ सदावतु। ॐ सर्ववर्णात्मिकायै स्वाहा। पदयुग्मं सदावतु। ॐ वागधिष्ठातृदेव्यै स्वाहा। सर्वं सदावतु। ॐ सर्वकण्ठवासिन्यै स्वाहा। प्राच्यां सदावतु। ॐ ह्रीं जिह्वाग्रवासिन्यै स्वाहाग्निदिशि रक्षतु। ॐ ऐं ह्रीं क्लीं सरस्वत्यै बुद्धिजनन्यै स्वाहा। सततं मन्त्रराजोऽयं दक्षिणे मां सदावतु। ऐं ह्रीं श्रीं त्र्यक्षरो मन्त्रो नैऋत्ये मे सदावतु। कविजिह्वाग्रवासिन्यै स्वाहा। मां वारुणेवतु। ॐ सर्वाम्बिकायै स्वाहा। वायव्ये मां सदावतु। ॐ ऐं श्रीं गद्यपद्यनिवासिन्यै स्वाहा। मामुत्तरेवतु। ऐं सर्वशास्त्रवासिन्यै स्वाहेशान्यै सदावतु। ॐ ह्रीं सर्वपूजितायै स्वाहा। चोर्ध्वं सदावतु। ऐं ह्रीं पुस्तकवासिन्यै स्वाहा। धो मां सदावतु। ॐ ग्रन्थबीजरूपायै स्वाहा। मां सर्वतोऽवतु। इति ते कथितं विप्रब्रह्ममन्त्रौघविग्रहम्। इदं विश्वजयं नाम कवचं ब्रह्मरूपकम्। पुरा श्रुतं धर्मवक्त्रात् पर्वते गन्धमादने तव स्नेहात्मया ख्यातं प्रवक्तव्यं न कस्यचित्। गुरुमभ्यर्च विधिवत् वस्त्रालङ्कारचन्दनैः प्रणम्य दण्डवत् भूम्यै कवचं धारयेत् सुधीः। पञ्चलक्षजपेनैव सिद्धन्तु कवचं भवेत्। यदि स्यात् सिद्धकवचो बृहस्पति समो भवेत्। महावाग्मी कवीन्द्रश्च त्रैलोक्यविजयी भवेत्। शक्नोति सर्वं जेतुं च कवचस्य प्रसादतः। इति श्री ब्रह्मवैवर्तपुराणान्तर्गत प्रकृतिखण्डे चतुर्थाध्याये सरस्वती विश्वविजयकवचं सम्पूर्णम्। नीलाम्बरो नीलवपुः किरीटी गृधस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरु ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवत सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। चन्द्रमण्डलमध्यस्थं रुद्रं भालेति विस्तृते। तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवितः। मात्राद्यं मातृकामौलिं वेदकल्पतरुः फलं। यो जपेत् स भवेत् विश्व वैभवां पदमीश्वरी। कूर्चं बीजं कुलाचार विचार कुशलः शिवः। यो जपेत्तस्य वक्त्राब्जे नरेनर्तिः भारती। देवेशाकाशबीजान्ते बिन्दुबिम्बेन्दुमण्डितम्। चिन्तयेत्यो विभो चित्ते स शिवाद्वयतां लभेत्। विसर्गं भृगुं भर्गं सर्वप्रलयकारणं। निसर्गतो भजेत्योऽन्तः लीयते स परे पदे। लक्ष्मीशब्दाक्षरं बिन्दु भूषणं यो जपेत्तव। करे लक्ष्मीर्मुखे वाणी तस्य शम्भुरणे जयः। युगं देव यो जपेद्बीजसन्निधौ स सार्वभौमं साम्राज्यं भजेदन्ते स लोकताम्। शरदं वरदां वीर माधवी सविसर्गकाम्। जपेत्यः शरदं बोध धवलं तद्वशी भ्रमेत्। बीजं साकाशं जपेत्य कुशसंस्तरे सकौलिक शिरोरत्न रञ्जिताङ्घ्रियुगो भवेत्। शङ्काबीजं सरे फस्कं शम्भो पद्मासने जपेत् कङ्काल मालाभरणे भविता भैरवोपमः। अश्नबीजं जगद्बीजं तेजोरूपं च यो जपेत् तस्मै दास्यामि भो शम्भो द्विजं धाम सनातनम्। अकारं साकारं गिरीश तव मन्त्राचलगतं जपेद्यो हृत्पद्मे निरुपमपरानन्दमुदितः स साम्राज्यं भूमौ भजति रजनीनायककला लसन्मौलिप्रान्ते व्रजति शिवसायुज्यपदवी बिन्दुभूषणत्रिकोणरसार स्वारणस्फुरदजारत्रिवृत्ते भूगृहाद्यमिति चक्रमण्डले त्वां निषण्णं मुषसि स्मराम्यहं नानाविधानर्घ्यविभूषणाढ्यं निःशेषपीयूषमयूखबिम्बे निःषण्णमीशानमशेषशेषवाणिनुतं मृत्युहरं नमामि। इति स्तोत्रं दिव्यं सकलमनुराजैकनिकषं पठेद्यः पूजान्ते शिवगृहे वार्चनविधौ रणे जित्वा वैरान् भजति नृपलक्ष्मीं स्वमहसा भवेदन्ते वीरः सकलसुरसेव्यः शिवमयः। कूर्चं बीजं कुलाचार विचार कुशलः शिवः यो जपेत्तस्य वक्त्राब्जे।